ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ ऐक्यमत्यसूक्तम् ॐ संसमिद्युपसेवृषन्नग्ने विश्वान्यर्य इळस्पते समिध्यसे स नो वसून्याभरा सङ्गच्छध्वं संवदध्वं संवोमनांसि जानताम् देवाभागैयथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रदेवः समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानिवः समानमस्तु वो मनो यथा वस्सु सहासति ॐ शान्तिः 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 हरिः ॐ।